अष्टादशः सर्गः प्रविष्टायां हुताशं तु वेदवत्यां स रावणः पुष्पकं तु समारुह्य परिचक्राममेदिनीं ततो मरुतं नृपतिं यजन्तं सह दैवतैः उषीरबीजमासाद्य दधर्शसतुरावनः संवर्तो नाम ब्रह्मर्षिः भ्राता बृहस्पतेः याजयामास धर्मज्ञः सर्वैर्देवगणैर्वृतः दृष्ट्वा देवास्तु तद्रक्षो वरदानेन दुर्जयम् तिर्योनिम् समाविष्टास्तस्य धर्षणभीरवः इन्द्रोमयूरसंवृत्तो धर्मराजस्तु वायसः धनाध्यक्षो हंसश्च वरुणो भवत् अन्येष्वपि गतेष्वेवं देवेश्वरि निषोदन रावणप्राविशद्यज्ञं सारमेय इवा शुचिः तं च राजानमासाद्य रावणो रक्षसाधिपः प्राहयुद्धं प्रयच्छेते निर्जितोऽस्मीति वा वद ततो मरुतो नृपतिः को भवानित्युवाच तम् अवहासं ततो मुक्त्वा रावणो वाक्यमब्रवीत् अकुतूहलभावेन प्रीतोऽस्मि तव पार्थ धनदस्यानुजं यो मां नावगच्छसि रावणम् त्रिषु लोकेषु कोण्योऽस्ति यो न जानाति मे बलं भ्रातरं येन निर्जित्य विमानमिदमाहृतं ततो मरुत् स नृपः सं रावणमथा ब्रवीत् धन्यः कलो भवान् येन चेष्टो भ्रातरणे जितः न त्वया सदृशश्लाघ्यस्त्रिषु लोकेषु विद्यते कं त्वं प्राक् केवलम् चरित्वा लब्धवान् वरम् श्रुतपूर्वं हि न मया भषसे यादृशं स्वयं तिष्ठेदानीं न मे जीवन् प्रति दुर्मते अद्य त्वां निशीतैर्बाणैः प्रेषयामि यमक्षयं ततश्चरासनं गृह्य सहायकांश्च नराधिपः रणाय निर्ययौ क्रुद्धः संवर्तोमार्घमावृणात् स स्नेहसंयुक्तं मरुत्तं तं महान् ऋषिः श्रोतव्यं यदि मद्वाक्यं सम्प्रहारो न ते क्षमः माहेश्वरमिधं सत्रम् असमाप्तं कुलं दहेत् दीक्षितस्य कुतो युद्धं क्रोधित्वं दीक्षिते कुतः संशयश्च जये नित्यं राक्षसश्च सुधुर्जयः सन्निवृत्त गुरोर्वाक्यान्मरुतपृथ्वीपतिः विसृज्य सशरं चापं स्वस्थो मुखमुखोऽभवत् ततस्थ निर्जित मा घोषयाम सहीषुकवणों जयतीचर हर्षाद विमुक्वाय तत्रस्ता महर्षी नज्ञता हृधिरैस्तेषाम् पुनः सम्प्रयमहीम् रावणे तु गते देवाः सेन्द्राश्चैव दिवौकसः ततः स्वां योणिमासाद्य तानि सत्त्वाणि चाब्रुवन् हर्षात्तदा ब्रवीदिन्द्र मयूरम् नीलबर्हिणम् प्रेतोस्मीतव धर्मज्ञ भुजंगाधीनते भयम् इदं नेत्र सहस्रं तु यत् तर्हे भविष्यति वर्षमाणे मय मुदं प्राप्स्यसे प्रीति लक्षणाम् एवमिन्द्रो वरं प्रादान मयूरस्य सुरेश्वरः नीलाखिल नराधिप सुराधिपाद्वरं प्राप्य गता सर्वेऽपि बर्हिणः धर्मराजो ब्रवीद्रामप्राङ्वं शेवाय सम्प्रति पक्षेस्त्वास्मि सुप्रीतः प्रीतस्य वचनम् शृणु यथान्ये विविधरोगैः पीड्यन्ते प्राणिनो मया तेन ते प्रभविष्यन्ते मयि प्रीतेन संशयः मृत्युस्तस्ते भयं नास्ति वरान् मम विहङ्गम यावत्त्वां न वदिष्यन्ते नरास्तावद्भविष्यसि ये च मद्विषयस्था वये मानवाक्षुधयार्दिताः त्वयि भुक्ते सुतृप्तास्ते भविष्यन्ते स बान्धवाः वरुणस्त्वब्रविद्धं सं गङ्गातोयविचारिणम् श्रूयतां प्रीतिसंयुक्तं वच रथेश्वर वर्णो मनो रमसौम्यश्चन्द्रमण्डल सन्नibh भविष्यति तव उदग्रः शुद्धफेनसमप्रभः मत्शरीरं समासाद्य कांतो नित्यं भविष्यसि प्रापस्यसे चातुलां प्रीतिम ये तन्मे प्रीति हंसानां हि पुराराम न वर्ण पाण्डुरः पक्षाणीलाग्रसंविताः क्रोढा शष्पाग्रनिर्मलाः अताब्रवीत्त्वैश्रवणः कृकलासं गिरौ स्थितं हैरण्यं सम्प्रयच्छामि वर्णं प्रीतस्तवा यहं सद्रव्यं च शिरोनित्यं भविष्यति तव क्षयम् एष काञ्चन को वर्णो मत्प्रीत्या ते भविष्यति एवं दत्त्वा वरांस्तेभ्यस्तस्मिन् यज्ञोत्सवे सुराः निवृत्ते सह राज्ञाते पुनः स्वभवनं गताः इत्यार्षे श्रीमद् रामायणे वाल्मीक्यादिकाव्ये उत्तरकाण्डे अष्टादशः सर्गः